ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಕಾಲಭೈರವ ದೇವರು ಕೆಟ್ಟದ್ದನ್ನು ನಾಶ ಮಾಡುವ ದೇವರು. ಕಾಲಭೈರವ ದೇವರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಎಲ್ಲ ರೀತಿಯ ಭಯ ದೂರವಾಗ್ತದೆ, ಮೃತ್ಯು ಭಯ ನಾಶವಾಗ್ತದೆ, ಕಂಟಕ ಮತ್ತು ಸಂಕಟದಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ, ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ, ಶತ್ರುಬಾಧೆ ದೂರವಾಗ್ತದೆ ಮತ್ತು ಇಷ್ಟಪಟ್ಟ ಫಲಗಳು ನಮಗೆ ಸಿಗ್ತವೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ಕರಾಳದಂಶ್ರ ಮೋಕ್ಷಣಂ ಅಂತ ಇದೆ. ಇದರ ಅರ್ಥ, ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿನಿತ್ಯ ಕೇಳಿದ್ರೆ ಉಗ್ರ ಭಯಂಕರ ಕಷ್ಟಗಳು ಕೂಡ ಕಳೀತವೆ ಅಂತ. ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ನಾವು ದೇವರಲ್ಲಿ ಪ್ರತಿನಿತ್ಯ ಏನನ್ನು ಬೇಡಬೇಕು ಅಂತ ತಿಳ್ಕೊಳ್ವ. ಇದು ನಿಮಗೆ ಅರ್ಥವಾದ್ರೆ ಜೀವನದ ಎಷ್ಟೋ ಸಮಸ್ಯೆಗಳು ತಾನಾಗಿ ತಾನೇ ಪರಿಹಾರವಾಗ್ತವೆ. ಇದು ನಿಮಗೆ ಅರ್ಥವಾದ್ರೆ ಜೀವನದ ಎಷ್ಟೋ ಸಮಸ್ಯೆಗಳು ತಾವಾಗಿ ತಾವೇ ಪರಿಹಾರವಾಗ್ತವೆ. ದೇವರಲ್ಲಿ ಏನನ್ನು ಬೇಡಬೇಕು ಅಂತ ಹೇಳುವ ಮುಂಚೆ ನಾನು ನಿಮಗೆ ಒಂದು ಕಥೆಯನ್ನು ಹೇಳ್ತೇನೆ. ಒಂದು ಸಣ್ಣ ಮಗು ತನ್ನ ತಂದೆಯ ಬಳಿ ಹೋಗಿ ನನಗೆ ಒಂದು ಬ್ಲೇಡ್ ಕೊಡಿ ಅಂತ ಕೇಳ್ತದೆ. ಆಗ ತಂದೆಯವರ ಮಗನಿಗೆ ಕೇಳ್ತಾರೆ, ಬ್ಲೇಡ್ ತಗೊಂಡು ನೀನೇನು ಮಾಡ್ತೀಯ ಅಂತ. ಆಗ ಮಗು ಹೇಳ್ತದೆ, ನಾನು ಬ್ಲೇಡ್ ತಗೊಂಡು ಮೈ ಮೇಲೆ ಗಾಯ ಮಾಡ್ಕೊಳ್ತೇನೆ ಅಂತ. ಇಲ್ಲಿ ವಿಷಯ ಏನಂದ್ರೆ, ಮಗುವಿಗೆ ಗಾಯ ಮಾಡಿದ್ರೆ ಕೆಂಪು ಬಣ್ಣದ ನೀರು ಹೊರಗೆ ಬರ್ತದೆ, ಅದು ನೋಡ್ಲಿಕ್ಕೆ ಚಂದ ಇರ್ತದೆ ಅಂತ ಗೊತ್ತಿದೆ ಅಷ್ಟೇ. ಆದರೆ ಗಾಯ ಆದ್ರೆ ನೋವಾಗ್ತದೆ, ಮಾತ್ರೆ ತಗೊಳ್ಬೇಕು ಅಂತ ಗೊತ್ತಿಲ್ಲ. ಆದ್ರೆ ಅಪ್ಪನಿಗೆ ಇದು ಗೊತ್ತಿದೆ. ಹಾಗಾಗಿ ಅಪ್ಪ ಏನು ಮಾಡ್ತಾರಂದ್ರೆ ತನ್ನ ಮಗುವಿಗೆ ಪ್ಲಾಸ್ಟಿಕ್ ಇಂದ ಮಾಡಿದ ಬ್ಲೇಡನ್ನು ಕೊಡ್ತಾರೆ. ಈ ಕಥೆಯ ಮೂಲಕ ನಾನು ಏನು ಹೇಳ್ತಿದ್ದೇನೆಂದ್ರೆ, ತುಂಬಾ ಸರ್ತಿ ನಮಗೆ ಬೇಕು ಅಂತ ಅನ್ನಿಸುವ ವಸ್ತು ಅಥವಾ ವ್ಯಕ್ತಿ ನಮಗೆ ಒಳ್ಳೆಯದು ಮಾಡ್ತದೆ ಅಂತ ನಾವು ಅಂದ್ಕೊಳ್ತೇವೆ. ಆದರೆ ಅದು ನಿಜವಾಗಿ ನಮಗೆ ಒಳ್ಳೆಯದೋ ಅಥವಾ ಕೆಟ್ಟದೋ ಅಂತ ದೇವರಿಗೆ ಮಾತ್ರ ಗೊತ್ತಿರ್ತದೆ. ಹಾಗಾಗಿ ದೇವರ ಬಳಿ ನಾವು ಯಾವತ್ತೂ ಹೀಗೆ ಬೇಡ್ಕೊಳ್ಬೇಕು, ದೇವರೇ ನನಗೆ ಯಾವುದು ಒಳ್ಳೆಯದು ಅಂತ ನಿಮಗೇ ಗೊತ್ತಿದೆ, ನನಗೆ ಯಾವತ್ತೂ ಒಳ್ಳೆಯದನ್ನೇ ಮಾಡಿ ಮತ್ತು ಒಳ್ಳೆಯದನ್ನೇ ಕೊಡಿ ಅಂತ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಗಾಯತ್ರಿ ದೇವಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ವೇದಮಾತಾದೇವಿ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು GN Shetty. GN ಶೆಟ್ಟಿಯವರೇ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿನಿತ್ಯ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಕಾಲಭೈರವ ದೇವರು ಯಾವ ದೇವರ ಅಂಶ? ಎ, ಶಿವದೇವರ ಅಂಶ, ಬಿ, ಶ್ರೀ ವಿಷ್ಣುದೇವರ ಅಂಶ, ಸಿ, ಶ್ರೀ ಕೃಷ್ಣದೇವರ ಅಂಶ, ಡಿ, ಬ್ರಹ್ಮದೇವರ ಅಂಶ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕಾಲಭೈರವ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಕಾಲಭೈರವಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲ್ಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ರತ್ನಪಾದುಕಾ ಪ್ರಭಾಭಿರಾಮ ಪಾದಯುಗ್ಮಕಂ ನಿತ್ಯಮದ್ವಿತೀಯಮಿಷ್ಟದೈವತಂ ನಿರಂಜನಂ ಮೃತ್ಯುದರ್ಪನಾಶನಂ ಕರಾಳದಂಶ್ರಮೋಕ್ಷಣಂ ಕಾಶಿಕಾಪುರಾಧಿನಾಥ ಕಾಲಭೈರವಂ ಭಜೆ. ರತ್ನಪಾದುಕಾ ಪ್ರಭಾಭಿರಾಮ ಪಾದಯುಗ್ಮಕಂ ನಿತ್ಯಮದ್ವಿತೀಯಮಿಷ್ಟದೈವತಂ ನಿರಂಜನಂ ಮೃತ್ಯುದರ್ಪನಾಶನಂ ಕರಾಳದಂಶ್ರಮೋಕ್ಷಣಂ ಕಾಶಿಕಾಪುರಾಧಿನಾಥ ಕಾಲಭೈರವಂ ಭಜೆ. ರತ್ನಪಾದುಕಾ ಪ್ರಭಾಭಿರಾಮ ಪಾದಯುಗ್ಮಕಂ ನಿತ್ಯಮದ್ವಿತೀಯಮಿಷ್ಟದೈವತಂ ನಿರಂಜನಂ ಮೃತ್ಯುದರ್ಪನಾಶನಂ ಕರಾಳದಂಶ್ರಮೋಕ್ಷಣಂ ಕಾಶಿಕಾಪುರಾಧಿನಾಥ ಕಾಲಭೈರವಂ ಭಜೆ. ರತ್ನಪಾದುಕಾ ಪ್ರಭಾಭಿರಾಮ ಪಾದಯುಗ್ಮಕಂ ನಿತ್ಯಮದ್ವಿತೀಯಮಿಷ್ಟದೈವತಂ ನಿರಂಜನಂ ಮೃತ್ಯುದರ್ಪನಾಶನಂ ಕರಾಳದಂಶ್ರಮೋಕ್ಷಣಂ ಕಾಶಿಕಾಪುರಾಧಿನಾಥ ಕಾಲಭೈರವಂ ಭಜೆ. ರತ್ನಪಾದುಕಾ ಪ್ರಭಾಭಿರಾಮ ಪಾದಯುಗ್ಮಕಂ ನಿತ್ಯಮದ್ವಿತೀಯಮಿಷ್ಟದೈವತಂ ನಿರಂಜನಂ ಮೃತ್ಯುದರ್ಪನಾಶನಂ ಕರಾಳದಂಶ್ರಮೋಕ್ಷಣಂ ಕಾಶಿಕಾಪುರಾಧಿನಾಥ ಕಾಲಭೈರವಂ ಭಜೆ. ರತ್ನಪಾದುಕಾ ಪ್ರಭಾಭಿರಾಮ ಪಾದಯುಗ್ಮಕಂ ನಿತ್ಯಮದ್ವಿತೀಯಮಿಷ್ಟದೈವತಂ ನಿರಂಜನಂ ಮೃತ್ಯುದರ್ಪನಾಶನಂ ಕರಾಳದಂಶ್ರಮೋಕ್ಷಣಂ ಕಾಶಿಕಾಪುರಾಧಿನಾಥ ಕಾಲಭೈರವಂ ಭಜೆ. रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे। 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 रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं। काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं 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 काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं। मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं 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 मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं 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 भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं। काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं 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 काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं। मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं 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 मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं ಕಾಶಿಕಾಪುರಾಧಿನಾಥ ಕಾಲಭೈರವಂ ಭಜೆ. ಧನ್ಯವಾದಗಳು.